ॐ हरिः ॐ। सन्नो मित्रा संवरुणा सन्नो भवतवर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रम। ॐ नमस्ते ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि अवत्वं माम अववक्तारम् अवश्रोतारम् अवतु माम् अवतु वक्तारम्। ॐ यच्छन्दसामोषभो विश्वरूप छन्दोभ्यो अद्यमुता सम्बभो समेन्द्रो मेधया शृणोतु अमृतस्य देवधारणो भूयासम्। ॐ शरीरं मे विचर्षणं जिह्वा मे मधुमतमा कर्णाभ्यां मे भूरिवे ध्रुवम् ब्राह्मणकोशोऽसि मेधया पिहितः स्मृतं मे गोपाय। ॐ अहं भूक्षशरीरिव कीर्तिः पुष्टं गिरिरिव ऊर्ध्वा पवित्रो वाजिनीव स्वतमस्मि द्रविणं स्वजशं स्मितामृतोषित इति त्रिशङ्कुवेदानुवचनं शान्तिपाठं पूर्णम्। ॐ अपवित्रः पवित्रो वा सर्वावस्थागतोऽपि वा यः स्मरितं नरिकाक्षुभायाभ्यन्तरशुचिः। ॐ पृथ्वी त्वया धूता लोकादिवीतं विष्णुना धुता तन्धार्य मां पवित्रं कुरु शासनं। ॐ तीक्ष्णद्रष्टमहाकाय कल्पाददहनोपं भैरवाय नमः तुभ्यमनुज्ञां दातुमर्हसि। ॐ कालभैरवाय नमः वटुभैरवाय नमः शीताङ्गभैरवाय नमः रुरुभैरवाय नमः कपालभैरवाय नमः कल्पान्भैरवायै नमो नमः। ॐ अस्य श्रीगणपति श्रीलक्ष्मीनारायण दत्तात्रेय श्रीबालकृष्णवासुदेवनारायण
मामेश्वर शिव शालिग्राम पूजन रत्ने दिव्य ऊर्जा स्थापना हेतुअर्थम पूजनम अहम करिष्ये। ओम भूर्भुवः स्वः श्रीमन्महागणाधिपतिदेवताभ्यो नमोऽस्तु ते। ओम श्री कृष्णाभ्यां नमो नमः। हरिः ओम। सुगंधित अत्र जल अभिषेकम श्री गजानन गणाधिपति महाराज कृपादया प्रसन्नता प्राप्त्यर्थे पूजनम अहम करिष्ये। चंदनम सुगंध द्रव्यम जले अभिषेकम करिष्ये। ओम। श्री गणेशाय नमः। ओम ओम नमस्ते गणपतये। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमे केवलं कर्तासि त्वमे केवलं धर्तासि त्वमे केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मा असि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चातादव पुरतादवोदरातादव दक्षिणातादव चोर्ध्वातादवाधराता सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मय तमानन्दमय तं ब्रह्मय तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तदसि तति सर्वजगदिदं तयि लयमेष्यति सर्वजगदिदं तयि प्रत्येति तं भूमिरापनलो नीलो नभः त्वं चत्वारि वागपदानि तं गुणत्रयादिदः तमर्थात्रयादिदतं देत्रयादिदतं कालत्रयादिदतं मूलाधारतितोऽसि नित्यम् त्वं सतित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वमिन्द्र त्वमग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवः स्वरूपं गणादीन पुरमुच्चार्य वर्णादि तदनन्तरमनुस्वार परतरर्धेन्दुलसितं तारेण रुद्धमेतदनुसृतं गकारः पूर्वरूपमकारो मध्यं रूपमनुस्वार शान्तरूपम् बेन्दोरुतरवं नाददन्दानं थैन्दासन्देहि शैशागणेशविद्याः गणकरोषिः निचुन्दकालिछन्दः गणपतिदेवता ॐ गं गणपतये नमः। ॐ गं गणपतये नमो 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 गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ओम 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 एकदन्तं चतुर्हस्तं पाशं कुशधारिणीं रदं च वरदं हते विबाणमुषगदजम् रक्तं लम्बोदरं दुर्गकर्णकमृतवासतं रथगन्धालिताङ्गं रक्तपुष्पेषुजितं भक्तानुगमिनं देवं जगत्कारणमच्युतम् आर्विभूतं च सुचयादु प्रकृतिः पुरुषात्परम् एवं ध्यायन्त्यो नित्यं सं योगी योगिनां वरं नमो व्रात्पतये नमो गणपतये नमः प्रणपतये नमस्ते लम्बोदराय दन्ताय वेदनाशिने श्रीयुताय श्रीगुरुमूर्तये नमः।
ओम श्री गजाननाय नमः। ओम गणाधिपतये नमः। ओम लंबोदराय नमः। ओम एकदंताय नमः। ओम सुमुखाय नमः। ओम विकटाय नमः। ओम विघ्नेश्वराय नमः। ओम वज्रमूर्तये नमः। ओम भालचंद्राय नमः। ओम केतवे नमः। ओम विघ्नहरे नमः। ओम ओम मंगलमूर्तये नमः। श्रीमन्महागणाधिपतिदेवताभ्यो नमः। कृपादया प्रसन्नमो नमः। आदिव्याधिपादिनाशाय नाशाय श्रीमन्महागणाधिपतिदेवताभ्यो नमः। आदिव्याधि उपाधि नाशय नाशय श्रीमन्महागणाधिपति देवताभ्यो नमः। आदिव्याधि उपाधि नाशय नाशय श्रीमन्महागणाधि देवताभ्यो नमः। सर्वविघ्न हर तस्मै नमो नमः। सर्वविघ्न हर तस्मै नमो नमः। सर्वविघ्न हर तस्मै नमो नमः। ओम नवग्रहदेवताभ्यो नमः। ह्रीं सूर्याय नमः। ओम जपाकुसुम संकाशं काश्यपेयमहाधुतिं तमोरिं सर्वापनं प्रणतोऽस्मि दिवाकरम्। ओम सूर्याय नमः। ओम सोमाय नमः। ओम दधिशङ्कतुषाराभं शिरोधारणवसम्भवम् नमामि सथिनं सोमं शम्भुमुकुटभूषणम्। ओम मंगलाय नमो। धरणीगर्भसम्भूतं विद्युतकान्तिसमाप्रभं कुमारं शक्तिहतं तं मङ्गलं प्रणमाम्यहम्। ओम बुधाय नमः। ओम प्रियङ्गुकलिकाश्यामं रूपेणावृतिमम्बुजं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। ओम बृहस्पते नमो। देवानां च ऋषीणां च गुरुं काञ्चसन्निभं बुद्धिवतं त्रिलोकेशं तं नमामि बृहस्पतिम्। ओम शुक्राय नमः। हेमकुन्दमुनालाभं दित्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ओम शनिश्चराय नमः। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम राहवे नमः। अर्धकार्यमहावीर्य चन्द्रादिदेवमर्दनं सिंहकागर्भशम्भुतं तं राहुं प्रणमाम्यहम्। ओम कम्केतवे नमः। फलादकुसङ्कासं तारकाग्रहमतकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ओम भगवती आदिशक्ते नमः। ओम हरि ओम। अरुणकमलसंस्था तद्रजपुञ्जवर्णा करकमलधुतेष्ठाभिर्युग्माम्बुजा च मणिमुकुटविचित्रालङ्कृता कल्पजातैर्भवतु भुवनमाता सन्ततं श्रीये नमः। ओम ऐं ओम हिरण्यवर्णां हरिणीं सुवर्णरजतध्वजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो ममावह। ओम ऐं ओम ह्रीं ओम तामम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विदेयं गामश्वं पुरुषाणम्। ओम ह्रीं ओम श्रीं ओम अश्वपूर्वार्धमध्यामहस्तिनाथप्रबोधिनीं श्रियं देवीमुपाहये श्रीमां देवीयुषताम्। ओम श्रीं ओम क्लीं ओम काशोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं सूतां दर्वयन्तीं पद्मे चितां पद्मव्रणादामि होपये श्रियम्। ओम क्लीं ओम वरवरं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीमेन शतां तां मुने। ओम वद वद ओम वाग्वादिनी ओम आदित्यवर्णे तपसोदिजातो वनस्पति तव वृक्षपद्बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्य अलक्ष्मीः। ओम वाग्वादिनी ओम ऐं ओम
ओपेतु मां दिवसकः कीर्तिश्च मणिनादः प्रादुर्भूतोऽस्मि शूरात्रि अस्मिन् कीर्तिमुद्रिं ददातु मे ॐ ऐं ॐ शौं ॐ शोक्तिपाथामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्नोद मे गुहातम् ॐ शौं ॐ हंसः ॐ गन्धद्वारान्धुरादर्शानितपुष्टां कर्षिणीम् ईश्वरीधरभूतानां धामेहोपयेत्र्यम् ॐ शौं ॐ हंस ॐ घटद्वारान्धुरादर्शानितपुष्टां कर्षिणीम् ईश्वरीधरभूतानां धामेहोपयेत्र्यम् ॐ सोऽहं ॐ आं ॐ मानसः काममाकृतिं वाचः सत्यमसीमहि पशूनां रूपमानस्य मयि श्रीहस्रतां यशः ॐ आं ॐ ह्रीं ॐ कर्दमेन व्रजाभूता मयि सम्भवकर्दं श्रियं वाशय मे कुले मातरं पद्ममारणिम् ॐ ह्रीं ॐ क्रों ॐ आपः सृजन्तु स्निग्धानि चिक्लितसमे वै नीचते मातरं श्रियं वाशय मे कुले ॐ क्रों ॐ क्रीं ॐ आद्रायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जात्वेदो ममावह ॐ क्रीं ॐ स्त्रीं ॐ आद्रापुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जात्वेदो ममावह ॐ स्त्रीं ॐ हूं ॐ तामम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्यो स्वामिनिपुरुषाणम् ॐ हूं ॐ स्वाहा ॐ यः शुचिः प्रतो भूत्वा जोहुयादाजमन्वहं तोक्तं पञ्चदशर्च च श्रीकामशततं जपेत् ॐ स्वाहा ॐ ऐं शौं क्लीं ऐं ह्रीं श्रीं क्लीं वद वद वाग्वादिनी ऐं शौं हंस आं ह्रीं क्रौं क्रीं श्रीं हुं स्वाहा ॐ भूर्भुवस्वः शिवाय नमो नमः रुद्राय नमः हरि ॐ नमस्ते रुद्र हरि ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः याते रुद्र शिवा तनुर्घोरपापकाशिनी तया न तन्वासन्त मया गिरिशन्ता विचाकसीः जामे कुङ्गिरिषदहते बिभर्घ्यस्तवे शिवां गिरित्रदां गुरुमायि गुंसिः पुरुखं जगत् शिवेन वचसा त्वा गिरिशा चावदामसि यथा नः सर्वमी जगदयक्ष्मगुं सुमना अशतम् अद्य वोचदधिवक्ता प्रथमो देव्योऽभिखकम् अयिष सर्वाजम्बयन् सर्वासु जातुधान्यो धराचिः परासुवम् असो यताम्रो अरुण उत बभ्रुः सुमङ्गल जय चैनगुं रुद्रा अभितो दिक्षो सीताः सहस्रशो वेखागुं हेड ईमहे असोजो वसरपति नीलग्रीवो विलोहिताः भूतैनं गोपा अदृशन्नुदहार्यः सदृशो मृडयाधीनः नमोतो नीलग्रीवाय शत्राक्षाय मीरुखे अथो जे अस्य तत्त्वानो हन्तेभ्यो करन्नामः रामुच धन्वन समुभयो राजकन्युजां जातते हतैखवः पराता भगवो वप विज्ञन धनुः कपरदिनो विशल्यो बाणवारपूत अनेथन सजाइख आभुरस्य इखङ्गदिः जाते हेतिमिदुष्ट महते बभूवते धनुः तयास्मान् विशतस्वमयक्ष्मया परिभुज
परिते धनवनो हेतिरस्मान् व्रेणकतु विश्वतः अथो ज ईकुदितवारे अस्मन्निदेहितम् अवतत्यदन धनुष्टगुं सहस्राक्षसते कुदे निर्सिज शल्यानामुखा शिवो नः सुमना भव नमस्ते आयुधायानाददाय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकमान उक्षन्तमुतमानुषितम् मानोऽवधि पितरं मोतमातरं मानः प्रिया तन्वो रुद्ररीरिगः मानतो केतनये मान आयुधिमानो गोकुमानो अश्वेखुरीरिगः मानो वीरानुद्रभामिनो वधिरेह विग्मन्तः तदमित्वा हवामहे शिवाय नमः ॐ भव सर्वरुद्र ईशान विश्वदेवताभ्यो नमः ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनं पूजनीया महाकालमोकारं ममलेश्वरम् परल्यां वैजनाथं च डाकिन्यां शङ्करं सेतुबन्धे दुरामे सम्नागे दारुकावने वाराणस्यादु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारं दुषुणीशं शिवालयम् एतानि ज्योतिर्लिङ्गानि प्रदसायं पठे नर शतजन्मकृतं पापं स्मरणेन विनश्यति शिवाय नमः विष्णवे नमः ॐ औषधे चिन्तयेद विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणमतनुत्यागे त्रिधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्द सङ्कटे मधुसूदनम् कानने नारसिंह च पावके जलशायिनं जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामन चैव सर्वकार्येषु माधवम् ॐ विष्णवे नमः नारायणाय नमः गोविन्दाय नमः पूर्वे रक्षतु गोविन्द आग्नेयां गरुडध्वज यां यां रक्षतु वाराहो नारसिंहस्तु नैऋते वारुण्यां केशवो रक्षेद वायव्यां मधुसूदन उत्तरे श्रीधरो रक्षे ईशाने तु जनार्दन शङ्खो रक्षे च यज्ञाग्रे पुष्टे खड्ग तथैव च वामपार्श्वे गदा रक्षेद दक्षिणे तु सुदर्शन ब्रह्माणं माधवो रक्षेद चार्यपातु वामनम् रक्षाहीनं प्रियस्थानं तदसरुरक्षताध्वरी करकलितकपालः कुण्डली दडपाणिश तरुणतिमिरनिलो व्यालयज्ञोपवीति क्रतु समयसर्पया भिन्नविच्छेदहेतु जयति भृगुनाथः सिद्धिदः साधकानाम् श्री दत्तात्रेय भगवान की जय। ओम जय योगीश्वर दत्तदयाल, जय योगीश्वर दत्तदयाल, पूजैक जगमा प्रतिपार तृण सूया करी निमित प्रगट्यो जग कारण निश्चित ब्रह्मा हरिहरनु अवतार शरणागतनो तारणहार अंतर्यामी सतचित सुबहार सद्गुरु द्विभुज सोमु जोड़ी अन्नपूर्णा कर माय शांतिक मंडल कर सोहाय चाय चतुर्भुज षडभुज सारणंद बाहु दो निर्दल
આવ્યો શરણે બળ અજાણ ઊઢ દિગંબર ચાલ્યા પ્રાણ સુણી અર્જુન કેરો સાદ રેજ્યો પૂર્વે તું સાક્ષાત દીદી દીદી સિદ્ધિ અપાર અંતે મુક્તિ મહાપદ સાર એ તો આજે ખેમ વિલમ તો જવીના મુજને ના આલમ વિષ્ણુ શર્મા બીજ તાર્યો એમ જમ્યો શ્રાદ્ધમાં દીઘી પ્રેમ જંબદતી ત્રાસ્યાદે ગિરી મહેરદે ત્યાદતખે વિસ્તારી માયાદિતિ શૂરિન્દ્ર કરે હણાવ્યો તું દેવી લીલા કઈ કૈશર કીધી વર્ણવે પોતે સર્વ દોડ્યો આયુ સુતને કામ કીધો એને તે નિષ્કામ ઉદ્યાય તુને પરશુરામ શાદદી પ્રહલાદ કામ એવી તારી કૃપા અગાઢ ખેમ સુને ના મારો સાધોણતનાદી ખનનમાં કર અદવજ શિશુનો જોઈ દ્વિજત્રિકેરો સ્નેહ થયો પુત્ર તું નિસંદેશમાં તું ગામી કલતા કપા તાર્યો તું વિષેક કમાત પેટ પીઠથી તાર્યો વિપ્ર બ્રાહ્મણ છે ટુકાડ્યો ક્ષિપ્ર કરે કેમ ના મારી વાર જો આણી ગમ એક જ વાર સૂઝ કાચને આણ્યા ભદ્ર થયો કેમ ઉદાસીન જર વંદ્યા કેરા સ્વપ્ન કર્યા સફળતા સૂતના હરિદુર બ્રાહ્મણનો કોડ કીધા પૂરણ એના કોડ વંદ્યા બે થુતુજવી દેવ હર્યું દારિદ્ર તે તત્કે જાલર ખાઈ જીજ્યો એમ લીધો સ્વર્ણ ગઢ પ્રેમ બ્રાહ્મણ ત્રીનો મુદબર થાર કીધો સજીવન તે નિર્ધાર પીઠા જ પીડા કીધી દૂર વિપ્રપુત્ર ઉઠાડ્યો સોર હરિ વિપ્રપન હાથ રક્ષો ભત્રી વિક્રમદાસ નિમિષ માત્રે તંતુ કે પહોંચાડ્યો ત્રિશૈલે લેખ એક સાદયાર સુરુ ધરી દેવ રૂપરુ સંતોષ્યા નિવૃત સુજાતા પીપર ચાઓ સાક્ષાત યવન રાજની ટાળી વીર જાત પાદની તને નચીર રામ કૃષ્ણ રૂપે તેમ કીધી લીલા ઓવે તેમ સર્ગની કાવ્યાત વધુ પંખી પદજને સાત અધમ પદાર્ણ તારું નામ કથા સરેના શાશાકમ આદિ વ્યાધિ પાદિ સર્વ ટાળે સ્મરણ માધવાદિ સર્વ મુઠ ચોટના લાગે જાણ પામે ન સ્મરણે નિર્વાણ ઢાકણ સાકણ બેસા સુર ભૂત વિશાચ અસુર નાસે મુઠી દઈને તું દત તુન સાંભળતા મૂળ કરી પગાઈ જે એમ દત્તભાવની આ સપ્રેમ સુધરે તે ના બંને લોક રહીન તેને ક્યાંય શોક દાસી સિદ્ધિ તેની થાય દુઃખ દારિદ્ર તે ના જાય ભાવન ગુરવાણ તને કરી પાડા ભાવન સપ્રેમ યથાવકાશે નીતિ નિયમ તેને દડે ના કદીયમ અનેક રૂપે એ જ અભંગ વચતા નડે ન માયા રંગ સદ્ર નામે નામે એ ગતિ દિગંબર સંગ છે વંદુ તુજને વારંવાર વેદ સ્વાતારા નિર્ધાર થાકે વર્ણું તાજ્યા છે ગુણ રાખું બહુ પોતા વેશાનુભાવ તૃપ્તિ નો ઉદગાર તુણી હતે તે ખાશે માર તપસી તત્વમસી જય દેવોલો જય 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 ગુરુદેવ દત્ત ઓમ નમો ભગવતે વાસુદેવ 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 શ્રી ગણેશાય યસ્ય યસ્ય સ્મરણ માત્રેણ જન્મ સંસાર બંધનાત વિમોચતે નમઃ તસ્મૈ વિષ્ણવે પ્રભ વિષ્ણવે ઓમ નમઃ સમસ્ત ભૂતાનામાદિ ભૂભૂતાય ભૂતે અનેક રૂપ રૂપાય વિષ્ણવે પ્રભ વિષ્ણવે ઓમ વિશ્વમ વિષ્ણુ ષડકારો ભૂત ભવ્ય ભવદ પ્રભુ ભૂતાભૂતા ભૂત ભાવો ભૂતાત્મા ભૂત ભાવન ભૂતાત્મા પરમાત્મા ચ મુક્તાના પરમામ ગતિ અવ્યય પુરુષ સાક્ષી ક્ષેત્ર ગિવક્ષરી વચ યોગો યોગ વિધાનેતા પ્રધાન પુરુષેશ્વર નારસિંહ પુત્રીમાન કેશવ પુરુષોત્તમ સર્વ સર્વ શિવ સ્થાણુભૂતાદિનિધિરવ્યયમ સંભવો ભાવન ભ્રતા પ્રભવ પ્રભુરીશ્વર સ્વયંભૂ શંભુરાદિત્ય પુષ્કરાક્ષો મહાસ્વન અનાદિનિધનો દાતા વિધાતા ધાતુરુતમ અપ્રમેય ઋષિકેશ પદ્મનાભો અમર પ્રભુ વિશ્વકર્મા મનુતતાથ વિતઃ વિરુદ્ધ અગ્રાય શાશ્વત કૃષ્ણો લોહિતાક્ષ પ્રતર્દન પ્રભૂત ત્રિગુધામ પવિત્રમ મંગલમ પરમ
ईशानः प्राणद प्राणो ज्येष्ठः शेष प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदन ईश्वरो विक्रमी धन्वी मेघावि विक्रम क्रम अनुतमो दुरादसः कृतज्ञः कुटिरात्मवान् सुरेशः शरणं धर्म विश्वरेता प्रजाभवम् अहशवशरो व्यालः प्रत्ययः सर्वदर्शनम् अजः सर्वेश्वर सिद्धः सिद्धिः शर्वादिरच्युतम् भूषा कविरमेयात्म सर्वयोगविनिश्रुतम् वसुरसुमनाः सद्यः समात्मा संहितः समम् अमुदः पुण्डरीकासौचकर्मा उषाकुतिरुद्रो बहुशिरा बभ्रुविश्वयोनि शुचिस्रवम् अमृतः शाश्वतथाणो वरारोहो महातपम् सर्वगः सर्वविदवान् विचक्षिणो जनार्दन वेदो वेद विद्यांग वेदांग वेद वित कविः लोकादश शूरादश धर्मदश कुताकुत चतुरात्मा चतुर्युः चतुर्दश चतुर्भुज भ्राजिष्णुभोजनं भूता सहिनु जगदादिज अनध्यो विजो जेता विश्वयोनिः पुनर्वसु उपेन्द्रवामनः प्रासुर्मुगः सुजिरुजित अतीन्द्रः संग्रह सर्गो दूतात्मनीयमोयमम् वेद्य वेदेशदा योगी विरामाधवो मधोतीन्द्रियो महामायो महोषाहो महाबल महाबुद्धि महावीर्य महादति महाधुरि अनिदेशवबुद्धिमान् मे आत्मा महादृदुपमये श्वासो मयि व्रताशनिवासतां गति अनिरुद्धसुरानन्दो गोविन्दो गोविन्दापतिः मरीचिदमनोहसः सुवर्णभुज गौतम हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदुःखस्य सन्तातसन्धिमानथिर अजो दुर्मर्षण सातायुतात्मा चुरार्यः गुरुतमुदां सत्यः सत्यपराक्रम निमेषो अनिमेषत्र विभाजस्पतिरुदारधियग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरण सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपातावर्तनो निवृतात्मा संवृत संप्रमदन् अहसंवर्तक वह निरनिरोधरणीधर सुप्रसाद प्रसन्नात्मा विश्वतु विश्वभुविभू सत्कर्ता सतुदसाधु जहु नारायणो नर असंख्यय ब्रह्मयत्मा विशेष सिद्धगुचुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधन उषायुषभ विष्णु सपर्वावशोधर वर्धन वर्धमान सविवेकः धृतिसागर सुभुजो दूतरो वागी महेन्द्र वसुधवसु नेकरूप बुहद्रूप शिविष्टप्रकाशन औजतेजो दूतिधर प्रकाशन प्रतापन रुद्रः स्पष्टाक्षरो मन्त्रचन्द्रासुभास्कर दूतिः अमृतासुधभवानु सदबिन्दुः सुरेश्वर औषधं जगतः सेतुः शतधर पराक्रम भूतभव्यवनाथः पवन पावनो नल कामः कामकुतकान्तः कामः कामव्रतप्रभु युगादिकुलुगावर्तुनिकमायो माथन अदृशो अव्यतुर्वच सहस्रजितनतजितम् इष्टो विशिष्ट शिष्टेश श्रीखण्डिन उष उष क्रोधः क्रोधकुतुकटायुष बाहुमैदरम् अच्युतः प्रथितः प्राणः प्राणदवासवानुज अपानिधिरधिष्ठानं ब्रह्मत प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यवरोधो वायुवान् वासुदेव भुवनभानुरादिदेव पुरन्दरम् अशोकस्तारणस्तारः सूरः सौरिजनेश्वर अनुकूलः सदा वरदः पद्मी पद्मनिवेक्षणं पद्मनाभो अरविन्दाक्षः पद्मगर्भ शरीरभूत महर्षिरुद्रुदात्मा महाक्षो गरुडध्वजम् अतुलः सर्वभूमिमः समयज्ञः विहरिः सर्वलक्षणलक्ष्मणलक्ष्मीवानसमितिजय वीक्षरो रोहितो मार्गोदामोदरतः महीधरो महाभागो वेगवानमितासनुद्भव शोभणोदेव श्रीकरो परमेश्वर करणं कारणं कर्ता विकर्ता गहनुगो व्यवसायो व्यवथान संस्थान तान ध्रुव परदेहि परमः स्पष्ट तुष्टपुरुषवीक्षणम् रामो वीरजो मार्गो नयो नयो अनय वीरः सति मता सेतु धर्म विदुतं वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवबुधुः हिरण्यगर्भ शत्रुतो यातवायुरजोषजः ऋतुः सुदर्शन कालः परमेति परिग्रह उग्रः संवत्सरो विश्रामिष्ठ दक्षिण विस्तारः थावरथाणु प्रमाणं बीजं जयम् अर्थो अनर्थ महाकोश महाभोग महाधन अनिविनथ विष्णु अबूर्धमयुगो महामगम् नक्षत्र नेमि नक्षत्रीक्षमः क्षाम समीहन यज्ञ इजमय च चक्रतुः शत्रं शतां गतिः सर्वदर्थी मुक्तात्मा सर्वज्ञानमूर्तमं धूरतः सुमुखः सूक्ष्मः सुदोषः सुखदः सुगतमनोहरोजितकृतवीरभावधारणम् स्वावन सवसव्यापिनी कर्मणिक कर्म कुतवसर्वसलोवशीरत्नगर्भोधनेश्वर धर्मगुद्धर्मी सदक्षरमक्षरम् अभिज्ञात सहस्रासुविदाता कुतलक्षणं गभति निमिहितत्वतः सिंहभूतमहेश्वर आदिदेवो महादेवो देवेशो देवभूतगुरु भूतरोगो देवता ज्ञानगम्य पुरातन
शरीरभूतभूतभूता कवीन्द्रपुरी दक्षिण सोमभूमृतभ सोमः पुरुजितपुरुषतम् वीणयो जयः सत्यसङ्गोदासः सततां पतिः जीवो विनेता साक्षी मुकुन्दोऽमितविक्रम अम्बुनिधिरनन्ततमहोदधिषयत अजो महारहस्वाभाजुजितामिन्द्रप्रमोदन आनन्दो नन्दनो नन्दः चतुर्मातृविक्रमः तेहि कपिलाचार्य कुतविमेदिनीपतिः श्रीपदतीर्थसाधुसमासुकुनादुद महावराह गोविंद सुषेण कनकागति भुजो गभीरो गहनुद चक्रगदाधर विद्याशांग अजित कृष्ण दृढ़ संग शणच्युत वरुण वारुण पुष्पपुष्कराक्ष महामन भगवान भगवान दीवन मालिहलायुध आदित्यो ज्योतिरादित्य सहिष्णु गतिशतम् सुधन्वाखण्ड पर सुदारुण द्रविणप्रदं दिवि स्फुगसृतुव्यासवाचस्पतिरयुनिजम् त्रिसाम सामगसाम निर्वाणं भेषजं भेषकं संन्यास उच्चम शान्तो निशशान्तिः परायणं शुभाङ्गशान्तिधरसष्टा कुमुदः कुवलेशयं भूयितो कुचिकुता उषभाषमुषप्रियम् अनिवर्ति निवृत्तात्मा संशयता धर्मभुजीवम् त्रिवत्सवक्षाः त्रिवास त्रिपदे श्रीमतावर त्रिदः त्रिशः त्रिनिवास श्रीनिधि श्रीभावरम् त्रिदः त्रिशः त्रिनिवास श्रीनिधि श्रीभावन श्रीधर श्रीकर श्रेय श्रीमालुरया स्वकेष्वङ्गशतानन्दो नन्दिज्योतिर्गणेश्वर विजयतात्मा विजयात्मा सतकीर्ति संशय उदीर्णः सर्वदा चक्षुर्निशसाधतिर् भूषय भूषण भूतिविशोक शोकनाथन अर्चिस्मान चितो कुम्भै सुधात्मा विशोधन अनिरुद्ध अप्रतिरत प्रद्युम्नमित विक्रमम् अनिवर्ति निवृत्तात्मा संहिता सेमगुच्छिव त्रिवत्सवक्षाः त्रिवासः त्रिपदे श्रीमतावरम् त्रिदः त्रिशः त्रिनिवासः त्रिनिधि श्रीभवन् त्रिधर त्रिकर त्रय त्रिमालुत्रयात्रय स्वसस्वङ्ग सदानन्दो नन्दिज्योतिर्गणेश्वरं विजितात्मा विजयात्मा सत्कीर्ति छिन्न संशयः उदीर्णः सर्वतः चक्षुरनिशः शाश्वतधीरम् भूषय भूषण भूति विशोक शोकनाथन अर्चिस्मान चित कुम्भै सुधात्मा विशोधन अनिरुद्धो अप्रतिरतः प्रद्युम्नो अमित विक्रम कालनेमिनिः विरह सौरिः शूरजनेश्वर त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिं कामदेवः कामपाल कामिकान्तः कुतकम् अनिदेशबाबु विष्णु वीरो अनंतो धनंजय ब्रह्मण्यो ब्रह्मभूत ब्रह्मा ब्रह्म ब्रह्मविवर्धन ब्रह्मविद ब्राह्मण ब्रह्म के ब्राह्मण प्रिय महाक्रम महाकर्म महादेज मुहूर्त महाकृत महायुद्ध महायज्ञो महाहविः तव्यः तव प्रियः स्तोत्रं तुते तुतारण प्रिय पूर्णः पूरिता पुण्य पुण्यकीर्तिर्नाम मानोजवर्धिनं करो सुहृता सुकृतव सुकृत वासुदेवो वशूर्वशुम्ना हविः शतगतिः तत्पदे शता शतभूति सत्परायण सूरसेनो यदुशेषः सन्निवास सुयामुनं भूतावास वासुदेव सर्वासु नीलयो नलदर्भः दर्भदुदुदुदुरोधा पराजित विषमुति महामुटिजितमुटितमुटिमान् अनेकमुटिरव्यतः सदमुटि सदानन् एकोनेकशवकनिमिष तद्वदमनुत्तमं लोकबन्धु लोकनाथो माधवो वत्सवशल सुवर्णवर्णो हेमांगो वरांग चन्दनागति वीरः विषमश्विनो दुदासीर अचल अचल अमानि मान्यो मान्यो लोक स्वामी त्रिलोक दुख सुमेधा मेध जोधनीय सति मेघाधराधर तेजभूषदोदितरः सर्वशत्रं भूतावरं प्रग्रहो निग्रहो व्यग्रो निकषो गदाग्रज चतुर्मुंडी चतुर्बाहु चतुर्भुज चतुर्गतिः चतुरात्मा चतुर्बाह चतुर्वेद विदकपात् समावर्तो निवृत्तात्मा दूजौ दूरतिक्रम दूर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहम् शुभांगो लोकसारंगः सुदन्तु तन्तुवर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमुद्भवः सुंदर सुन्दोरनाभ सुलोचन अर्कवासन शुंगी जयंत सरविजय सुवर्णबिन्दुरक्षुभ्यः सर्ववागीश्वरेश्वर महारथो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावन अनल कुमुद
कुन्दः कुन्दर कुन्दपर्जन्यपावनैल अनिलम् अमृतासुकमृतवपुः शर्वज्ञ शरदोमुः शूलवः सुव्रतः सिद्धः शत्रुजी शत्रुतापनन्यग्रोधोदुम्बर सदचाणुराद्रणी सुदन सहस्राजी शतजीव सत्यदा सतवान् अमुतिरनद्यो अचिन्त्य भयकुदवैनाथन अणुगुह कुतः स्थूलो गुण पुनिगुणमान दूध स्वदूध श्वास्य प्रागंसवंशवर्धन भारभूत कथितो योगी योगीशः सर्वकामद आश्रमः श्याम सुवर्ण वाजिवहन् धनुधरो धनुवेदो दण्डो धमयितादमम् अपराजितः सर्वशः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सतधर्मपरायणाभिप्राय प्रियारुहर प्रियकुतप्रीतिवर्धन् विहाय शकति ज्योतिः सुरुचिहुत भूमिवुः रविविरोचनः सूर्यः सविता रविरोचन् अनन्तभूतभुगवता सुखदुनिः कजोग्रज अर्णिविनशतामसि लोकादिशानमदभूत् सनातन कपिल कपिरव्यय स्वतिदः स्वतिभु स्वति स्वतिभुग स्वति दक्षिण आरुद्रः कुण्डली चक्रि विक्रम्युचित शासन सदातिग सदस शिशिर सर्वनिकर अक्रूरपेशरु दक्षु दक्षिण क्षमिनावर विद्वतम वितभय पुण्य पुण्यश्रवण कीर्तन उतारण दुष्कृतिहा पुण्य दुःस्वप्ननाशम् विरहारक्षण सन्तो जीवन पर्यवर्तितम् अनन्तरूप अनन्त श्रीजितमन्युपमुजितमन्युभयावः चतुरथो कविरत्नविदिशव्याधिसुदिशम् अनादिर्भूर्भूलस्मिः सुवीरुरुचिराङ्गद जननो जनजन्मादिविमुखिमपराक्रम् आधारनिलयो धाता बुधहास प्रजागर भूतगसत्तत्ता सत्पदाचार प्राणदः प्राणपण प्रमाणं प्राणनिलयः प्राणभूत प्राणजीवन तत्तविदेकात्मा जन्म मृत्युजरातिग घोरपूर्वा स्वातरुतारः सविता प्रपितामह यज्ञो यज्ञपति यज्वा यज्ञांगवाहन यज्ञबुद्धि यज्ञपुति यज्ञ यज्ञभुग यज्ञसाधन यज्ञान्तकुति यज्ञकुजमन्मनादेव च आत्मयोनिः सञ्जातो वैखान सामगायन देवकीनन्दन स्रष्टाक्षिति स पावनाथन सङ्घवुन्नन्दगिचक्री तारं धनवागदाधर रथाङ्गपाणिरुक्षोभ्यः स्वरप्रणायुधः स्वरप्रणायुधं नमैति नमो सुनताय शत्रुमूर्ते शत्रुपादाक्षिद्भाव शत्रुनानि पुरुषाय शाश्वते शत्रुकुटुधारिणे नमो नमः। ॐ भूर्भुवस्वः श्रीकृष्णाभ्यां नमः नारायणायै नमः गोविन्दाय नमः सङ्कर्षणाय नमः अच्युताय नमः केशवाय नमः श्रीधराय नमः त्रिकराय नमः श्रीशताब्दते नमो नमः। पुरुषोत्तम योग श्रीभगवानुवाच ऊर्ध्वामूलमदः साकं सुतं प्राहुरव्ययम् छन्दांसि यस्य वर्णानि यस्तं वेद स वेदविदम् अधश्चोर्ध्वप्रसूस्तादस्य शाखा गुणप्रबुधा विषयप्रबलम् अधश्च मूलाननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपं चेतदुपलभ्यते नान्तो न चार्दिन च सम्प्रतिष्ठा अस्वस्थमेनं सुविरूढमूलं शङ्खसद्रेन्द्रेण चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ते भूयः तमेव चाद्यं पुरुषं प्रपदि यतः प्रवृत्तिः पृष्ठा प्राणिं निर्माणमोहाजितशङ्खदोषाध्यात्मनित्यविनिवृत्तकामा द्वन्द्वे विमुक्ताः सुखदुःखसङ्गे गच्छन्तः मूढापदं यं तदं न तदभासयते सूर्यो न शताङ्को न पावक यद्गत्वा न निवर्तन्ते तद्धाम परं मम ममेवासो जीवलोके जीवभूतसनातन मनसतानि प्रवृत्तानि कर्षति शरीरं यद्वाप्नोति यच्चाप्तक्रामतीश्वर गृहीत्वेतानि संयादिवार्गतानि वास्या क्षोत्रं च सुखसनं च रसनं घ्राणमेव च अधिष्ठाय मनुष्याय विषयानुपशिवते भूतग्रामतं स्थितं वा विभुजान वा गुणान्वितं विमूढानां पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मनिवर्तितं यतन्तोऽप्यकृतात्मानो न पश्यन्त चेतस यदादित्यगतं तेजो जगदभासयजखिलं यच्चन्द्रमसि तत्तेजविधि मामकं कामाविषयभूतानि धारयाम्यमोजसा पुष्णामि चौषधि सर्वाहं सोमो भूत्वा ऋषात्मकः
अहं वैश्वानरो प्राणिनादेयमाश्रितः प्राणापानसमायुक्तः पचामन्यं चतुर्विधं सर्वस्य चाहमृति सन्निविष्टो मत्तः स्मृतिज्ञानं पवनं च वेदेश सर्वैरहमेव वेद्यो वेदान्तको वेदविदिचां द्वाविमो पुरुषो लोकेक्षरश्चाक्षरेव च क्षर सर्वाणि भूतानि कुटत्वक्षरुच्यते उत्तमः पुरुषत्वन्यपरमात्मनुदायत यो लोकत्रयमाविश विवर्त्य व्ययैश्वर यस्माक्षरमतीतो अमक्षरादबीजोतम् अतोऽस्मि लोके वेदे च प्रथितपुरुषोत्तम यो मामेव शम्भुरो जानाति पुरुषोत्तमं स सर्वतो भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुत्तमयानद् एतद्बुधवा बुद्धिमान् स्यात् कूटकुच्यश्च भारत ॐ गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयू महेन्द्रतनया चर्मणिवती वेदिका क्षिप्राविद्रोदी महासुरनदी चात्यागया गण्डकी पूर्णा पूर्णजले समुद्र संहितां कुर्यात् सदा मङ्गलम् ॐ गणानां त्वां गणपतिगुं हवामहे प्रियाणां त्वां प्रियपतिगुं हवामहे निधिन्नां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भदम् आरुमजाति गर्भदम् ॐ हं ह्यूं श ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव दनात् मृत्योर्मुक्षिमामृतात् ॐ हं ह्यूं श ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनात् मृत्योर्मुक्षिमामृतात् ॐ हं ह्यूं श ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव दनात् मृत्योर्मुक्षिमामृतात् ॐ हं ह्यूं श ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव दनात् मृत्योर्मुक्षिमामृतात् ॐ हं ह्यूं श ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव दनात् मृत्योर्मुक्षिमामृतात् ॐ हं ह्यूं श ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव दनात् मृत्योर्मुक्षिमामृतात् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते श्रीकृष्णाय नमः नारायणाय नमः नारायणाय नमः नारायणाय नमो नमः ॐ श्री गणेशाय नमः गजानन गणाधिपति गणम नायक देवता की कृपा बनी रहे। कुंडली में अगर मंगल प्रथम भाव, चतुर्थ भाव, सप्तम भाव, अष्टम भाव या द्वादश भाव में है तो वो मांगलिक कुंडली कहलाती है। इस प्रकार की मंगल की वजह से विवाह में विघ्न आता है। वक्त पर विवाह नहीं होता। अगर वक्त से पहले विवाह करते हैं तो शादी भंग भी हो सकती है। तो ये विघ्न की शांति के लिए अभी गजानन गणाधिपति गणनायक की श्री विग्रह को सुगंधित जल से अभिषेक किया। वो अथर्वशीष का पाठ आप सुने। दिया लगाए, गुड़ का भोग लगाए, गुलाब या जासूद के पुष्प से गजानन गणाधिपति महाराज के चरणों में अर्पण करें। हरिद्रा अक्षत अर्पण करके श्री गजानन के सम्मुख बैठे और श्री गणेशाय नमः और उसके साथ मंगलाय नमः ये मंत्र का जाप नित्य दिन करें। करीबन 90 दिन सतत ये मंत्र जपे। आप जिस जगह पर बैठे हो, जो स्थान आपने पसंद किया है, जो समय आपने पसंद किया है, वो स्थान नहीं बदलना, ना वो वक्त बदलना। वहाँ बैठना है स्वच्छ होकर, प्रसन्न होकर। वातावरण में थोड़ी धूप हो, सुगंधित हो तो अच्छा रहेगा। घी का दिया लगाएं। स्थान देवता, गृह देवता, ग्राम देवता, वातु देवता, क्षेत्रपाल देवता नमस्कार करें।
श्री गजानन गणाधिपति महाराज को, लक्ष्मी नारायण को, उमा महेश्वर को, सूर्य नारायण को, नवग्रह देवताओं को नमस्कार करें, गुरुदेव को नमस्कार करें, पितरों को नमस्कार करें, पूर्वजों को नमस्कार करें, जल तत्व, पृथ्वी तत्व, आकाश तत्व, वायु तत्व, अग्नि तत्व को नमस्कार करें, अपने आसन को नमस्कार करें और ये मंत्र आप जपें। मन एकाग्रता से भरपूर हो जाए और ये मंत्र आप जपें। आपकी इच्छा मंगल मूर्ति गजानन गणाधिपति पूर्ण कर देंगे। आपको यकीन रखना है, विश्वास रखना है और ये जो रत्न इस तरीके से आप पूर्ण श्रद्धा से इसे धारण करते हो, श्रद्धा रखते हो, तो ये रत्न में जो ऊर्जा, जो अभिषेक और मंत्र स्तोत्र के जरिए जो अभिषेक हुआ, ये शक्ति ये रत्न में संग्रहित हो गई। आप उसको श्रद्धा से धारण करें, आपका भला हो, आपका मंगल हो। ओम नमो नारायणाय।